या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा दोर्भिर्युक्ता चतुर्भिः अक्षमालां दधाना हस्तेनैकेन पद्मंसितमपि च शुकम् पुस्तकं चापरेण भासाकुन्देन्दुशङ्खस्फटिकमणिनिभा भासमानासमाना भासमाना समाना वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सुरा सुरा से पंकजा करे विराजत कमनीय पुस्तका विरंची पत्नी कमलासन स्थिता सरस्वती नृत्युवाचि मे सदा सरस्वती सरसीजकसर प्रभा तपस्विनीसितकमलासनप्रिया घनस्तनीकमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी सरस्वति नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा नमस्तुभ्यं सर्वदेवि नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षी शुद्ध ज्ञाने नमो नमः शुद्ध स्फटिक सूक्ष्म नमो नमः शब्द ब्रह्म चतुरहस्ते सर्वसिध्यै नमो नमः मुक्तालङ्कृत सर्वाङ्ज्ञै मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मनोमयि महायोगे वागीश्वरि नमो नमः वाण्यै वरदहस्तायै वरदायै नमो नमः वेद्यायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जन्यै गुणदीप्त्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञायै नमो नमः योगरूपे रमादेव्यै योगानन्दे नमो नमः दिव्यज्ञायै त्रिनेत्रायै दिव्यमूर्त नमो नम अर्धचंद्रजटाधारी चंद्रबिंबे नमो नम देवी चंद्रभूषे नमो नम अणुपे महारूपे विश्वरूपे नमो नम अणिमाद्यष्ट सिद्धा आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मदे पद्मवंशे च पद्मरूपे नमो नमः परमेष्ठ्यै परामूर्त्यै नमस्ते पापनाशिनी महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवाख्यायै ब्रह्मनार्यै नमो नमः कमलाकरपुष्पाच कामरूपे नमो नमः कपालीकर्मदीप्तायै कर्मदायै नमो नमः सायं प्रातः पठे नित्यं षण्मासात्सिद्धिरुच्यते चोरव्याघ्रभयन्नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रम् अगस्त्यमुनिवाचकं सर्वसिद्धिकरं नृणाम् ಸರ್ವಪಾಪ್ರಣಾಶನ ಇತಿ ಅಗಸ್ತ್ಯ ಮುನಿ ಪ್ರೋಕ್ತ ಸ್ತೋತ್ರಂ ಸಂಪೂರ್ಣ ಈ ಅಗಸ್ತ್ಯ ಮುನಿಗಳಿಂದ ರಚಿತವಾಗಿರುವಂತಹ ಈ ಸ್ತೋತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯವು ಬೆಳಗ್ಗೆ ಮತ್ತು ಸಾಯಂಕಾಲದಲ್ಲಿ ಯಾರು ಪಠಿಸ್ತಾರೋ ಪಠಿಸುವುದಕ್ಕೆ ಆಗದೇ ಹೋದಲ್ಲಿ ಪಠತಾಂ ಶೃಣ್ವತಾಮಪಿ ಅಂದರೆ ಯಾರು ಪಠಿಸ್ತಾರೋ ಅಥವಾ ಯಾರು ಕೇಳಿಸ್ಕೊಳ್ತಾರೋ ಅವರೂ ಕೂಡ ವಿದ್ಯೆ ಸದ್ಬುದ್ಧಿಯನ್ನು ಹೊಂದುತ್ತಾರೆ ಅನ್ನೋದಾಗಿ ಹೇಳಲ್ಪಟ್ಟಿದೆ ಓಂ ತತ್ಸತ್